शिवाय। ओम श्री गोविंद गोविंद गोविंद। श्रीमद्भगवतो महापुरुषस्य विष्णोः राज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्री श्वेतवाराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोर्दक्षिणे पार्श्वे शताब्दे अस्मिन् वर्तमानव्यावहारिकचान्द्रमानेन प्रभवादीनां षष्ठ्याः संवत्सराणां मध्ये क्रोधीनाम संवत्सरे उत्तरायणे ग्रीष्मऋतौ वैशाखमासे कृष्णपक्षे आमावास्यां शुभतिथौ भरणीनक्षत्रयुक्तायां सौभाग्ययोगयुक्तायां नागवानकरणयुक्तायाम् एवं ग्रहगुणगणविशेषणविशिष्टायाम् अस्याम् आमावास्यां शुभतिथौ अस्य श्री भगवतः देवदेवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवस्य जगत्कुटुम्बिनः जगद्रक्षणार्थमवतीर्णस्य श्री श्रुतिकामाक्ष्यम्बिकायै समेत श्रीचन्द्रमौळीश्वरस्वामिनः कृपया अस्य यजमानस्य गोत्रोद्भवस्य अमुक् नक्षत्रे अमुक् राशौ जातस्य शर्मणः तद्धर्मपत्न्याः अमुक् नक्षत्रे अमुक् राशौ जातायाः अमुक् नाम्याः सहकुटुम्बानां शरीरे विद्यमान वर्तिष्यमान सकलरोग निवारणद्वारा संपूर्ण आरोग्यता सिद्ध्यर्थम् एवं अप्राप्य लक्ष्मी प्राप्तिद्वारा प्राप्य लक्ष्मी गृहे स्थिरनिवास सिद्ध्यर्थम् एवं आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं विशेषतः श्री श्रुतिकामाक्ष्यम्बिकायै समेत श्री चन्द्रमौळीश्वर स्वामिनः संपूर्ण अनुग्रह प्रसाद सिद्ध्यर्थं रुद्रपारायणाख्यं कर्म करिष्ये इति संकल्प्य ओम